मन्दस्मितशतकं। बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेळीभुवे कामाक्ष्याः घनसारपुञ्जरजसे कामद्रुहश्चक्षुषां मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे। सध्रीचे नवमल्लिकासु मनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमहसां नैसर्गिकाय त्विषे स्वधुन्यासह युध्वने हिमरुचेरर्धासनाध्यासिने कामाक्ष्याः स्मितमञ्जीरधवलिमा द्वैताय तस्मै नमः। कर्पूरद्युतिचातुरीम् अतितरामल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधति दोषाकरीणां त्विषां क्षुल्लानेव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितांशुलहरी कामप्रसूरस्तु मे। या पीनस्तनमण्डलोपरिलसत्कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्या शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी। येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुला कक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभाम् अन्तेव सत्प्रक्रियां कामाक्ष्या ममतां हरन्तु मम ते हासद्विषामङ्कुराः। आशासीमसु सन्ततं विदधति नैषाकरीं व्याक्रियां काशानाम् अभिमानभङ्गकलना कौशल्यमा बिभ्रति ईशानेन विलोकिता सकुतुकं कामाक्षि ते कल्मषा क्लेशापायकरी चकास्ति लहरी मन्दस्मितज्योतिषाम्। आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्दर्पस्य विभोर्जगत्त्रयजयप्राकट्यमुद्रानिधेः यस्माश्चामरचातुरीं कलयते रश्मिच्छटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते। शम्भोर्या परिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिणीकृतमृदुस्यन्दां कलिन्दात्मजां कल्माषीकुरुते कलङ्कसुषमां कण्ठस्थली चुम्बिनीं कामाक्ष्यास्मितकन्दली भवतु सा कल्याणसन्तोहिनी। जेतुं हारलतामिव स्तनतटीं सञ्जग्मुषी सन्ततं। गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपा स्रोतसि। लब्धुं विस्मयनीयतामिव हरं रागाकुलं कुर्वती। मञ्जुस्ते स्मितमञ्जरी भवभयं मध्नातु कामाक्षि मे। श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती। शीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ती सदा। स्वाभाव्याद् अधराश्रितापि नमताम् उच्चैर्दिशन्ती गतिम्। कामाक्षी स्फुटमन्तरा स्फुरतु नस्त्वन्मन्दहासप्रभा।